त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रि आयुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशाखैबिल्वपत्रैश्च ह्यच्छिद्रैः कोमलैशुभे शिवपूजां करिष्यामि ह्येकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्ध्यन्ति सर्वपापेभ्यो एकबिल्वं शिवार्पणं शालिग्रामशिलामेकां विप्राणां जातु चार्पयेत् सोमयज्ञमहापुण्यम् एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेयशतानि च महादानम् एकबिल्वं शिवार्पणं लक्ष्म्यास्तनुत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणं बिल्वाष्टकमिदं पुण्यं ह्यः पठे शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकम् सम्पूर्णम्